जीवन विशिष्ट गृहाभाव निश्चयः एव बहिर्भाव विषयकः इति चेत् तर्हि अस्याः अर्थापत्तेः कारणं किं प्रमाणं किम् अर्थापत्तिः इति शब्दः प्रमायामपि वर्तते प्रमाकरणेपि वर्तते तत्र उच्यते इयमेव संसृष्टधीः अर्थापत्तिः इति अवगम्य शाम्यतु भवान् किं पुनस्तस्याः कारणम् इति प्रश्नः समाधानं वदति द्वयोः गृहाभाव जीवनयोः परस्पर प्रतिघात इति ब्रूमः जीवनं गृहाभावश्च अनयोः परस्पर प्रतिघातः भवति जीवनं गृहाभाव इति अनयोः परस्पर प्रतिघातः भवति विरोधः इति कथम् इति चेत् जीवनस्य गृहाभावस्य च कः विरोधः जीवनस्य गृहाभावस्य च कः विरोधः इति चेत् उपपादयति नद्यास्तीरे फलानि सन्ति इति कश्चन उक्तवान् परेण न सन्ति इति उक्तं नद्यास्तीरे फलानि सन्ति इति केनचित् उक्तम् अन्येन न सन्ति इत्युक्तं तदानीं श्रो बलाबलम् अजानानः मिथः प्रतिहतम् उभयं बुध्यते मिथः प्रतिहतम् उभयं बुध्यते न च अन्यतरदपि त्यक्तुं ग्रहीतुं वा शक्नोति नद्यास्तीरे पञ्चफलानि सन्ति इत्युक्तौ न सन्ति इत्युक्ते बलाबल विशेषम् अजानानः श्रोता किं नद्यास्तीरे पञ्चफलानि सन्ति वा न सन्ति वा अनयोः एकतरं पक्षं ग्रहीतुम् अशक्तः भवति तथापि तु न सत्त्वासत्त्वे समुच्चिनोति विरोधात् किं कर्तव्यं नद्यास्तीरे पञ्चफलानि सन्ति वा न सन्ति वा सत्त्वं स्वीकुर्मः वा असत्त्वं स्वीकुर्मः वा उभयोर्मध्ये एकमपि स्वीकर्तुं न शक्नोति तर्हि उभयं स्वीकुर्मः नद्यास्तीरे पञ्चफलानि सन्ति न सन्ति तद् कर्तुं न शक्यते विरोधः सत्त्वम् अस्ति चेत् असत्त्वं नास्ति असत्त्वं चेत् सत्त्वं नास्ति एवम् इहापि देवदत्तः गृहे वा बहिर्वा अवस्थितः इति केनचित् प्रमाणेन ज्योतिषशास्त्रेण अवगतमिति मन्यताम् अन्येन गृहे नास्ति इति उक्तम् उभयं समुचितं गृहे वा बहिर्वा अस्ति गृहे नास्ति इत्युक्तं तर्हि परस्पर प्रतिघाति प्रतीयते गृहे नास्ति इति ज्ञातं गृहे वा बहिर्वा अस्ति इति ज्ञातं तर्हि परस्पर प्रतिघातः तर्हि अयं प्रतिघातः कथं समाधेयः सः गृहे वा बहिर्वा अस्ति गृहे नास्ति विरोधः अयं विरोधः फल सद्भाव असद्भाववत् असमाधेयः नास्ति फल सत्त्वम् अस्ति चेत् असत्त्वं नास्ति असत्त्वम् अस्ति चेत् सत्त्वं नास्ति अतः अयं विरोधः तत्र समाधेयः नास्ति परन्तु अत्र समाधेयः वर्तते समुच्चयः कर्तुं शक्यते अयं विरोधः बहिर्भावकल्पनया समाधातुं शक्यते अयमेव विशेषः अवगम्यते वा तत्र फलानि सन्ति न सन्ति इति वाक्यद्वयम् अस्ति अर्थद्वयबोधकं तत्र समाधानं कर्तुं न शक्यते अवगम्यते वा अत्र तु समाधातुं शक्यते अयमेव विशेषः तेन प्रमाणसिद्धयोः द्वयोः अर्थयोः परस्परं प्रतिघातः अर्थान्तरकल्पनया समाधेयत्वेन आलोच्यमानः अर्थापत्तेः कारणम् पश्यतु नद्यास्तीरे पञ्चफलानि सन्ति न सन्ति इति वाक्यद्वयम् उक्तं तत्र अस्माभिः कुत्रापि अनाप्तोक्तत्वनिश्चयः नास्ति परन्तु अत्र किं भवति विरोधः वर्तते सः गृहे वा बहिर्वा अवस्थितः इति ज्ञातं गृहे नास्ति इति ज्ञातं गृहे अवस्थितः इति अंशस्य गृहे अनवस्थितः इति अंशस्य च विरोधः वर्तते किं कर्तव्यं तत्र बहिरवस्थितः इति अंशः कल्प्यते बहिरवस्थितः इति अंशः यदि स्वीक्रियते तर्हि अयं विरोधः समाधीयते इत्युक्तम् एवञ्च प्रमाणसिद्धयोः द्वयोः अर्थयोः जीवन गृहाभाव रूपयोः अर्थयोः परस्परं प्रतिघातः
अर्थान्तरकल्पनया समाधीयते समाधीयते समाधेयत्वेन आलोच्यमानः अर्थापत्तेः कारणम् इदम् आलोचनमेव अर्थापत्तेः कारणम् अर्थापत्तिस्तु जीवनविशिष्टगृहाभावज्ञानम् अर्थापत्तिस्तु जीवनविशिष्टगृहाभावज्ञानम् जीवनसहितगृहाभावज्ञानम् अर्थात् बहिर्भावज्ञानम् जीवनसहितगृहाभावज्ञानं नाम बहिर्भावज्ञानमेव अर्थ परन्तु तस्य कारणं किम् एतादृश आलोचना आलोच्यमानः इति कथं प्रयोगः आलोचना प्रतिघातः एव कारणं विरोधः एव अर्थापत्तिः अर्थापत्तिप्रमाणम् अर्थापत्तिप्रमितिस्तावत् जीवनविशिष्टगृहाभावज्ञानम् अथवा बहिर्भावज्ञानम् बहिर्भावज्ञानम् इति वक्तुं शक्यते जीवनविशिष्टगृहाभावज्ञानम् इति वा वक्तुं शक्यते तत्समाधानाय च अर्थान्तरकल्पना अर्थापत्तिः प्रमाणान्तरम् अनुमानात् अर्थापत्तिः तत्समाधानाय भवति तत्समाधानाय प्रतिघातसमाधानाय अत्र फलसद्भाव फलवाक्ये तावत् समाधानं नास्ति अत्र तु समाधानं कर्तुं शक्यते यश्चायं प्रतीतस्य प्रमाणान्तरेण प्रतिघातः स एव अर्थापत्तिः अर्थ अनुपत्तिः इत्युच्यते प्रतीत अन्यथानुपत्तिः इति प्रतीत्यन्यथानुपत्तिः इति द्वयम् अस्ति तत्त्वचिन्तामणौ उक्तमस्ति प्रतीत अन्यथानुपत्तिः प्रतीति अन्यथानुपत्तिः इति न यश्चायं प्रतीतस्य प्रमाणान्तरेण प्रतिघातः स एव अनुपत्तिः स एव अर्थानुपत्तिः इत्युच्यते प्रमाणान्तरेण यः प्रतिघातः वर्तते प्रतीतस्य स एव अर्थानुपत्तिः इति उच्यते अवगतं वा प्रतीतस्य प्रमाणान्तरेण यः प्रतिघातः विरोधः एव किं भवति विरोधः एव प्रमाणं प्रतीतानुपत्तिः स्वारस्यमस्ति जीवनं प्रतीतं गृहाभावोऽपि प्रतीतः प्रमाणान्तरेण प्रतिघातः ज्ञातः जीवति इत्युच्यते सा गृहे नास्ति इत्युच्यते गृहे नास्ति सा कथं जीवति इति सः तावत् प्रतिघातं विरोधं प्रमाणान्तरेण जानाति इति भवतु अर्थापत्तिः प्रमाणम् अनुमानं तु अर्थापत्तावेव अन्तर्भवति एतावत्पर्यन्तं किमुक्तम् अनुमाने अर्थापत्तिः अन्तर्भवतु इति पृष्टम् इदानीम् उच्यते अनुमाने नान्तर्भवतु अर्थापत्तिः अर्थापत्तौ अनुमानम् अन्तर्भवतु अर्थापत्तौ अनुमानम् अन्तर्भवतु तथा हि यत्र यत्र धूमः तत्र तत्र अग्निः इति अवगतम् तत्र यत्र धूमः तत्र तत्र अग्निः इति अवगतं वा पर्वतस्य धूमवत्ता अवगता इदमेव पक्षधर्मता इत्युच्यते यत्र यत्र धूमः तत्र तत्र अग्निः इति अवगतिः व्याप्तिज्ञानम् अस्ति पक्षधर्मता ज्ञानम् अस्ति यदि पर्वते अग्निः न स्यात् तदा धूमवत्ता वा मिथ्या स्यात् एवं किल पर्वते यदि अग्निः न स्यात् तदा धूमवत्ता मिथ्या भवेत् सर्वधूमवताम् अग्निमत्वं मिथ्या स्यात् पश्यतु पर्वते अग्निः यदि न स्यात् तदा तत्र धूमवत्वम् अस्माभिः अवगम्यते किल तत् धूमवत्वं मिथ्या भवेत् धूमज्ञानं मिथ्या स्यात् अथवा सर्वे धूमवन्तः अग्निमन्तः इति ज्ञानं भ्रमः स्यात् यतः धूमवत्यपि पर्वते वह्निर्नास्ति इति भवता उच्यते किल धूमवत्यपि पर्वते अग्निः नास्ति इति भवता उच्यते अतः सर्वधूमवतां वा अग्निमत्वं मिथ्या स्यात् कथं तदुभयमपि अमिथ्या स्यात् इति अग्निमत्वं कल्प्यते तत्र तदुभयमपि अमिथ्या कथं स्यात् पश्यतु धूमवत्वं पर्वते मिथ्या न भवितुमर्हति सर्वधूमवताम् अग्निमत्वं मिथ्या न भवितुमर्हति अतः अग्निमत्वं कल्प्यते एवञ्च धूमवत्वं हि वह्निमत्वं विना नोपपद्यते सर्वधूमवताम् अग्निमत्वं नोपपद्यते यदि पर्वते वह्निर्न धूमवती पर्वते वह्निर्न स्यात् यदि धूमवती वह्निर्न स्यात् धूमवत्वं मिथ्या स्यात् यदि सर्वधूमवत्सु यदि धूमवती वह्निमत्वं न स्यात् तर्हि सर्वधूमवतां वह्निमत्वं न स्यात् एवञ्च
सर्वधूमवतां वह्निमत्वम् अनुपपद्यमानं सत् धूमवती वह्निमत्वं साधयति। अत्र किमर्थं वाक्यद्वयम् उक्तं ज्ञायते? एतेषां सिद्धान्ते अनुमितिद्वयम् उच्यते। एका अनुमितिः सर्वे धूमवन्तः वह्निमन्तः इति एका अनुमितिः, व्याप्तिग्रहणमेव अनुमितिः इति उच्यते यते। द्वितीया अनुमितिः पर्वतो वन्यमान् इत्यनुमितिः। पर्वतो वन्यमान् इत्यनुमितिं मनसि निधाय उक्तं यदि पर्वते अग्निर्न स्यात् तदा धूमवत्ता मिथ्या स्यात् इति। सर्वधूमवतां वा अग्निमत्वं मिथ्या स्यात् इति उक्तं किल, तत् सर्वे धूमवन्तः अग्निमन्तः इति अनुमितिः इति अस्माभिः उक्तं किल, तत् मनसि निधाय उच्यते। तत्र पूर्वम् उक्तम् अन्येपि अतीत अनागत व्यवहित विप्रकृष्टाः सर्व एव धूमवन्तः अग्निमन्तः धूमवत्वात् परिदृश्यमान महानसादिवत् इति अनुमानं पूर्वम् उक्तमस्ति। अनुमानपरिच्छेदे आरम्भे प्रकृतमनुसरामः। तथा च अनुमानम् अर्थापत्तिरेव इति पूर्वपक्षः। स्यादेवं यदि सर्वधूमवताम् अग्निमत्वम् अनुमानात् अन्येनावगतं स्यात् न त्वेवमस्ति। सिद्धान्ती वदति सर्वे धूमवन्तः अग्निमन्तः इति अयं विषयः अनुमानात् भिन्नेन ज्ञातं चेत् वक्तुं शक्यते। बहुदुक्तं युज्यते। कोऽर्थः? यदि पर्वते धूमवत्वं यदि पर्वते वह्निर्न स्यात् तर्हि पर्वते वह्निमत्वं विना धूमवत्वं न उपपद्यते इत्युक्तम्। अन्यत् किमुक्तं? पर्वते धूमवत्वं हि पर्वते वह्निमत्वं यदि न स्वीक्रियते तदा सर्वधूमवतां वह्निमत्वं न स्यात् इति उच्यते। द्वितीय अनुपत्तिः सर्वधूमवतां वह्निमत्वं हि पर्वते वह्निमत्वं विना नोपपद्यते इत्युक्तम्। अत्र पृच्छति पर्वते वह्निमत्वं विना सर्वधूमवतां वह्निमत्वं नोपपद्यते इति उच्यते किल भवता। सर्वधूमवतां वह्निमत्वं कथं ज्ञातं? पर्वते वह्निमत्वं विना धूमवत्वं अनुपपन्नम् इति वक्तुं शक्यते। पर्वते वह्निमत्वं विना धूमवत्वम् अनुपपन्नम् इति वक्तुं शक्यते। कथं वक्तुं शक्यते इति चेत् धूमवत्वं तु अस्माभिः दृष्टमस्ति। पर्वते वह्निमत्वं विना धूमवत्वम् अनुपपन्नम् इति वक्तुं शक्यते। पर्वते वह्निमत्वं विना सर्वधूमवतां वह्निमत्वम् अनुपपन्नम् इति कथं वक्तुं शक्यते? सर्वधूमवतां वह्निमत्वं प्रथमतः ज्ञातव्यं। ज्ञायते चेदेव पश्यतु सर्वे धूमवन्तः वह्निमन्तः भवन्ति। इदं तावत् यदि पर्वते धूमवती वह्निर् यदि न स्यात्, धूमवती पर्वते यदि वह्निर्न स्यात् तर्हि सर्वधूमवतां वह्निमत्वं मया गृहीतम् अनुपपन्नं स्यात् इति वक्तव्यं। परन्तु त्वया कथं गृहीतं सर्वधूमवतां वह्निमत्वम् इति? अनुमानेनैव ग्राह्यमस्ति। तदेव पूर्वोक्तमेव स्मारयति। न त्वेवमस्ति। अनुमानात् अन्येन प्रमाणेन सर्वधूमवत्सु वह्निमत्वं न ज्ञातं। दृष्टान्तधर्मिष्वेव हि धूमस्य अग्निनियमः अवगतः न सर्वत्र। स्पष्टं वदति। धूमः यत्र अस्ति तत्र वह्निरस्ति। इदं कुत्र ज्ञातं? दृष्टान्तधर्मिषु ज्ञातं। दृष्टान्तधर्मिष्वेव हि धूमस्य अग्निनियमः अवगतः न सर्वत्र। दृष्टान्तधर्मिष्वेव हि धूमस्य अग्निनियमः अवगतः न सर्वत्र। अवगतं वा? सर्वत्र ज्ञातं वा? लोके यत्र यत्र धूमः अस्ति तत्र सर्वत्र वह्निर्भवता ज्ञातो वा? न ज्ञातः। अनुमानात् तु सर्वधूमवताम् अग्निमत्तावगतिः इत्युक्तम्। अस्माभिः पूर्वमेव उक्तमस्ति। न च दृष्टान्तधर्मिष्वेव अवगतस्य अग्निनियमस्य सर्वधूमवत् अग्निमत्तां विना कश्चित् विरोधः येन अर्थापत्तिः स्यात्। कतिपयस्थलेषु अयं तावत् धूमः वह्निश्च सहेय वर्तते इति ज्ञातवान्। कतिपयस्थलेषु धूमवह्न्योः साहचर्यं गृहीतवान्। सः पुरुषः तस्य पुरुषस्य सर्वधूमवताम् अग्निमत्तां विना कः विरोधः भवति? मया केषुचित् पदार्थेषु वस्तुषु धूमवत्सु वह्निः अवगतः, साहचर्यं गृहीतम्।
पर्वतं प्रति आगतं मया अहं पर्वते अयं पर्वतः यदि वह्निमान् न स्यात् तर्हि तर्हि सर्वधूमवद वह्निमान् यदि न स्यात् तर्हि सर्वधूमवतां वह्निमत्वं न स्यात् इति मया वक्तव्यम्। तदनन्तरं प्रश्नः भवति सर्वधूमवतां वह्निमत्वं त्वया कथं ज्ञातम्? अनुमानभिन्नेन ज्ञातुं न शक्यते, अनुमानेन ज्ञातव्यम्। तदपि अनुमानं मास्तु तदपि अनुमानं मास्तु तदपि अनुमानं मास्तु तत्रापि अर्थापत्तिर्भवतु। मया यत् गृहीतं बहुषु स्थलेषु धूमवह्न्योः साहचर्यं तत् सर्वधूमवतां वह्निमत्वं विना न उपपन्नम् इति मया प्रथमतः अर्थापत्त्या ज्ञातव्यं। तदनन्तरं सर्वधूमवतां वह्निमत्वं तु पर्वते वह्निमत्वं विना अनुपन्नम् इति मया ज्ञातव्यम्। अर्थापत्तिद्वयम् अवगतं वा? अर्थापत्तिद्वयं मया तत्र स्वीकर्तव्यं, परन्तु इदम् अयुक्तं। कुतः? अर्थापत्तिद्वयं तावत् भवितुं नार्हति। सर्वधूमवतां वह्निमत्वं तु वह्निमत्वं विना सर्वधूमवतां वह्निमत्वं विना क्षन्तव्यं पर्वते वह्निमत्वं विना सर्वधूमवतां वह्निमत्वम् अनुपन्नम् इदं स्वीक्रियते। सर्वधूमवतां वह्निमत्वं विना कतिपय पदार्थेषु अग्निधूमयोः साहचर्यम् अनुपपन्नम् इति तु नास्ति। कः विरोधः? कतिपय स्थलेषु अग्निधूमयोः साहचर्यं भवितुम् अर्हति। सर्वे धूमवन्तः वह्निमन्तः न भवितुम् अर्हन्त्यपि, विरोधः नास्ति। अतः यत् अनुमानमिति मया उक्तं तत् अर्थापत्तौ नान्तर्भाव्यते। तस्मात् असंकीर्णविषयत्वाद् अनुमानमपि प्रमाणान्तरम् अर्थापत्तिरपि अनुमानमपि प्रमाणम् अर्थापत्तिरपि प्रमाणम्। अर्थापत्तिः पृथक् प्रमाणमिति अस्माभिः उक्तं। तत्र परस्परप्रतिघातः अर्थापत्तिः इत्युक्तं, प्रमाणयोः परस्परप्रतिघातः अर्थापत्तिः इत्युक्तम्। अनुमानं तु किं भवति? अनुमानं तु किं भवति इति चेत् तद् विलक्षणं भवति इति। सिद्धे च द्वयोः प्रामाण्ये येन नाम सर्वधूमवताम् अग्निमत्वम् अनुमानेन अवगतं तस्य पर्वतादिषु धूमदर्शनात् यद् अग्निविज्ञानं तद्वेधापि सम्भवति। दृष्टान्त परिदृष्ट नियम स्मरणाद्वा अनुमानम्। तत्र वदति द्वयोः प्रामाण्यं सम्भवति। सर्वधूमवताम् अग्निमत्वम् अनुमातव्यं वर्तते। तत्र अर्थापत्तिः न प्रमाणम्। अवगतं वा? एवञ्च यः पुरुषः सर्वधूमवताम् अग्निमत्वम् अनुमानेन अवगतवान् तस्य पर्वते अग्निविज्ञानं भवति किल, अनुमानेनापि भवति स्मरणाद्वा भवति। क्षन्तव्यं। तत्र सर्वधूमवतां वह्निमत्वम् अनिमीयते इत्युक्तं। सर्वधूमवतां वह्निमत्वम् अनिमीयते इत्युक्तं। एतावत् जातं वा? ततः परं पर्वते धूमं पश्यति, तत्र अग्निविज्ञानं वर्तते। तत् द्वेधापि सम्भवति इति। द्वेधापि सम्भवति इत्यस्य कोऽर्थः इति चेत् दृष्टान्त परिदृष्ट नियम स्मरणाद्वा अनुमानं प्रतिघात आलोचनया वा अर्थापत्तिः भवितुम् अर्हति, अनुमानमपि भवितुम् अर्हति। किं वदति अयम् इति चेत् पर्वतो वह्निमान् इत्यनुमितो अस्य आदरः नास्ति। पर्वतो वह्निमान् इत्यनुमितिः भवितुम् अर्हति अथवा अर्थापत्तिरपि भवितुम् अर्हति। सर्वे धूमवन्तः वह्निमन्तः इति तु अनुमितिरेव इति पार्थसारथिमिश्रस्य अभिप्रायः। सर्वधूमवताम् अग्निमत्वम् अनुमानेन अवगतं। दृष्टान्त परिदृष्ट नियम स्मरणात् वा अनुमानं। पर्वतो वह्निमान् इति या अनुमितिः वर्तते सा अनुमितिः व्याप्तिग्रहणेन भवति। तत्र इदं पश्यन्तु, सिद्धान्तं स्पष्टतया जानन्तु। तत्र किं भवति? सर्वे धूमवन्तः वह्निमन्तः इति अनुमितिस्तु इति तु अनुमितिः। पर्वतो वह्निमान् इत्यनुमितौ सर्वे धूमवन्तः वह्निमन्तः इति ज्ञानस्य आवश्यकता नास्ति।
कथम् इति चेत् वदामि केषुचित् दृष्टान्तेषु धूमवन्यो साहचर्यं गृह्णाति तथा व्यभिचारज्ञानं तु नास्ति व्यभिचारज्ञानं तु नास्ति पर्वतवन्यमानि तर्वितर् भवितुमर्हति परन्तु तार्किकाः सर्वे धूमवन्तः वन्यवन्तः यत्र यत्र धूमः तत्र तत्र वह्निः इति ज्ञानं वदन्ति किल तद्ज्ञानम् अनुमितिः इति अस्माभिरुच्यते तज्ज्ञानम् अनुमितिः इत्युच्यते तदेव अत्र दृष्टान्त परिदृष्ट नियम स्मरणात् साक्षात् अनुमितिः अथवा प्रतिघात आलोचनया वा अर्थापत्तिः इति वा वदतु कोऽपि दोषः नास्ति तस्माद् अर्थापत्तिः प्रमाणान्तरं यापि क्वचित् अवस्थितस्य देवदत्तस्य अन्यत्र सर्वत्र अभाव प्रतिपत्तिः सापि अर्थापत्तिः पश्यतु कुत्रचित् अवस्थितः देवदत्तः सः अन्यत्र कुत्रापि नास्ति इति ज्ञायते अर्थापत्तिः तथापि मूर्तस्य युगपत् कार्त्स्न्येन अनेकदेश सम्बन्धः न घटते इति स्वशरीरे अवगतम् अस्माकं शरीरं मूर्तं भवति इदं तावत् क्वचित् अवस्थितं वर्तते युगपत् कार्त्स्न्येन अनेकदेश सम्बन्धः अस्य शरीरस्य नास्ति इदम् अस्माकं शरीरम् अस्मिन् देशे सम्बद्धम् इदानीं यत्र अहम् उपविशामि तत्र कार्त्स्न्येन सम्बद्धम् अन्यत्र सम्बन्धः न भवति युगपत् कार्त्स्न्येन अनेकदेश सम्बन्धः अहं कार्त्स्न्येन अत्र अस्मि चेत् अन्यत्र कार्त्स्न्येन न भवामि युगपत् अनेकदेश सम्बन्धः मूर्तस्य भवति अयं हस्तं प्रसारयति चेत् तत्र अत्र अस्ति अन्यत्रापि अस्ति परन्तु कार्त्स्न्येन उभयत्र नास्ति अनेकत्र नास्ति कार्त्स्न्येन एकत्रैव भवति इदं स्वशरीरे ज्ञातं स्वशरीरस्य हि क्वचित् अवस्थितस्य ततः अन्यत्र सर्वत्र अभावः दृश्यादर्शनेन अवगतः दृश्यादर्शनं नाम योग्यानुपलब्धिः योग्यानुपलब्ध्या मया किं ज्ञातम् अहम् अन्यत्र नास्मि वयं बहुत्र यदि भवितुं शक्नुमः तर्हि बहु कार्यं साधयितुं शक्यते एकस्मिन् समये वाक्यार्थसभाद्वये उपवेष्टुं शक्यते एकस्मिन् समये तत्र श्रीरङ्गेपि स्थातुं शक्यते तिरुपति विद्यापीठेपि स्थातुं शक्यते एकस्मिन् समये तत्रापि कार्यं कर्तुं शक्यते अत्रापि कार्यं कर्तुं शक्यते एकस्मिन् समये उभयत्र भवितुं नार्हति मूर्तपदार्थः तर्हि अन्यत्र मम शरीरं नास्ति इति कथं ज्ञायते मम शरीरं कथं नास्ति इति कथं ज्ञायते दृश्यादर्शनेन ज्ञायते मम तु बहु आशा वर्तते सर्वदा श्रीरङ्गे भवितव्यं प्रतिदिनं कावेरी स्नानं कर्तव्यं श्रीरङ्गे भवितव्यं यथाशक्ति रङ्गनाथस्य दर्शनं कर्तव्यं भगवतः इति मम बहु आशा वर्तते अस्मिन् जन्मने तु अहं न करिष्यामि मम आगामि जन्म नास्ति इदानीं पश्यतु मम आगामि जन्म नास्ति इति मया उक्तं किल दृढतया कथमिति अनन्तरं वदामि इदानीं समयः तत्र इदं फलति वा अहम् अत्र किल अस्मि पश्यन्तु मया सर्वदा एवं चिन्त्यते श्रीरङ्गे मया पठितं काञ्चीपुरे मया मम कार्यम् आरब्धं तिरुपतौ प्रतिदिनं भगवद्दर्शनं न क्रियते चेदपि वृषगिरिसविधेषु व्याजतो वासभाजाम् इति तत्र गिरिसन्निधौ आसम् इदानीं किं जातम् अस्माकं सम्प्रदाये एतानि मुख्यक्षेत्राणि श्रीरङ्गं तिरुपति क्षेत्रम् अनन्तरं काञ्चीपुरं मुख्यानि क्षेत्राणि तद्विहाय अहं क्षेत्रभिन्ने कुत्रचित् इदानीम् उपविष्टः अस्मि अत्र अस्माकं समीपे अन्यदपि मुख्यं क्षेत्रं वर्तते परन्तु तत्र स्थीयते चेदपि समीचीनं तत्रापि न स्थीयते किल यादवाद्रिः वर्तते अस्तु इदानीं दृश्यादर्शनेन सर्वत्र अभावः अन्यत्र सर्वत्र अभावः अवगतः अतः अन्यस्यापि देवदत्तादेः युगपद अनेकदेश सम्बन्धः नास्ति इति अनुमीयते
देवदत्तस्य युगपत् अनेकदेशसम्बन्धः कार्त्स्न्येन नास्ति कार्त्स्न्येन अनेकदेशसम्बन्धः नास्ति मूर्तत्वात् यथा मम शरीरम् इति वक्तुं शक्यते किल देवदत्तस्य शरीरं कार्त्स्न्येन एकस्मिन् समये अनेकेषु स्थलेषु सम्बद्धं न भवति मूर्तत्वात् यथा मम शरीरम् इति अनुमानं भवति ततः देवदत्तं क्वचित् प्रत्यक्षेण अवगच्छन् युगपद् अनेकदेशाः सम्बद्धं च अनुमानेन अवधारयन् उभयोपत्ये देशान्तरेषु सर्वेषु अभावं कल्पयति किं भवति अन्यस्यापि देवदत्तादेः युगपत् अनेकदेशसम्बन्धः नास्ति इति अनुमीयते इत्युक्तं सः एवम् अनुमानं करोति अनेकदेशसम्बन्धः नास्ति इति अवगतवान् इतः परं प्रश्नः भवति अनेकदेशसम्बन्धः नास्ति इति अवगतं प्रश्नः कः देवदत्तः इदानीं श्रीरङ्गे वर्तमानः काञ्च्यां नास्ति वा अस्ति वा इति प्रश्नः नास्ति इत्यत्रापि अनुमानमेव भवति कुत्रचित् देवदत्तं प्रत्यक्षेण अयं सामान्यतः अयं पुरुषः देवदत्तस्य युगपद् अनेकदेशसम्बन्धो नास्ति इति अवगतवान् साक्षादेव देवदत्तं श्रीरङ्गे पश्यति दृष्ट्वा देवदत्तः श्रीरङ्गे अस्ति इति ज्ञातवान् तर्हि अयं देवदत्तः अन्येषु देशेषु इदानीं नास्ति इति अनुमानेन अवधारितवान् पूर्वोक्त अनुमानेन अवधारितवान् युगपत् अनेकदेशसम्बन्धाभावम् अनुमिनोति अनन्तरम् अयं चिन्तयति देवदत्तस्तु अत्र अस्ति युगपद् अनेकदेशसम्बन्धः अस्य नास्ति इति मया अनुमितम् इदानीं काञ्च्याम् अस्ति वा न वा इति प्रश्नः अवतिष्ठते काञ्च्यां नास्ति इति कल्पयति कथम् उदाहरणं मया उक्तं किल पर्वतः वन्यमान् इत्यत्र सर्वे पर्वताः सर्वे धूमवन्तः वन्यमन्तः इति अवगतं पर्वतम् आगतः तत्र धूमः वर्तते अनेन धूमेन पर्वतो वन्यमान् इति अनुमिनोति सर्वे धूमवन्तः वन्यमन्तः इति अनेन पूर्वम् अनुमितं पर्वतः वन्यमान् इति अवगन्तव्यं किल अनुमानेन तद्भवति तद्वत् प्रकृतेपि देवदत्तस्य युगपद् अनेकदेशसम्बन्धः भावः अनुमानेन अवगतः इयम् एका अनुमितिः अस्य सविधे वर्तते देवदत्तस्तु कुत्रचित् प्रदेशे श्रीरङ्गे प्रत्यक्षीकृतः प्रश्नः आगतः अयं देवदत्तः काञ्चीपुरे अस्ति वा पार्श्वे उत्तमरकोइल् क्षेत्रे अस्ति वा तिरुवानकावल् मध्ये अस्ति वा प्रश्नः भवति वा न वा तदानीं देवदत्तः अन्यत्र कुत्रापि अन्यत्र नास्ति कुतः युगपद् अनेकदेशसम्बन्धः भावात् इति देशान्तरेषु अभावग्रहणमपि अनुमितिरेव ननु अनुमानमेवेदं भवति देवदत्तः अधुना सर्वत्र नास्ति गृहे अवस्थितत्वात् मद्वत् बहु सम्यक् उक्तं भवता सर्वेषु अभावं कल्पयति इत्युक्तं किल कल्पना नाम अर्थापत्तिः भवता उक्ता परन्तु इदं वाक्यम् अनुमानवदेव भवति इदं वाक्यम् अनुमानवदेव दृश्यते तर्हि कल्पना इति कथम् उच्यते भवता इति प्रश्नः कल्पना चेत् तस्य आशयः कः इति चेत् देवदत्तः प्रत्यक्षेण कुत्रचित् अवगतः युगपत् अनेकदेश असम्बन्धः अनुमानेन अवगतः युगपत् अनेकदेश असम्बन्धः अनुमानेन अवगतः तर्हि विरोधः भवति युगपत् अनेकदेश असम्बन्धः ज्ञातः देवदत्तस्तु अत्र प्रत्यक्षीकृतः अयम् अत्र अस्ति युगपद् अनेकदेशेषु नास्ति तर्हि किं वक्तव्यम् अस्माभिः एतद्व्यतिरिक्तदेशे नास्ति इति कल्पनीयम् एतद्व्यतिरिक्तदेशे अस्य अभावं विना प्रत्यक्षेण अवगतत्वं प्रत्यक्षेण एकत्र देशे अवगतत्वं युगपद् अनेकदेश असम्बन्धश्च न संगच्छेते विरोधः तत्र अस्ति प्रत्यक्षेण एकत्र अवगतिरस्ति युगपद् अनेकदेश असम्बन्धश्च अनुमानेन अवगतः वर्तते अनयोर्विरोधः विरोधे सति विरोधशमनं कथं क्रियते एतद्व्यतिरिक्तदेशेन असत्वेन विरोधशमनं क्रियते युगपद् अनेकदेश असम्बन्धः नाम कुत्रापि नास्ति इत्यर्थः सामान्यतः तथा अर्थः गृहीतः अनेन अत्र अस्ति इति ज्ञातं
तर्हि किं कर्तव्यम्? एतद् व्यतिरिक्तदेशे अस्ति इति अर्थापत्या समाधेयम्। अवगतं वा? परन्तु अर्थापत्ति इति किमर्थम् उच्यते? अनुमानमित्येव उच्यताम्। अनुमानमित्येव उच्यताम्। युगपद् अनेकदेश असम्बन्धः ज्ञातः। प्रत्यक्षः भवति देवदत्तः, अत्र प्रत्यक्षो भवति अत्र देवदत्तः। तर्हि किमत्र किमत्र अनुमातव्यं? किमत्र अनुमातव्यं? देवदत्तः देवदत्तः अन्यत्र नास्ति इति अनुमातव्यम् इति। तदेव पृच्छति, अनुमानमेव किल। अर्थापत्तिः कथं भवति इति चेत् सत्यं देवदत्तेन सह एकदेशावस्थितस्य सम्भवति। सम्यक्, कश्चित् देवदत्तेन सह एकस्मिन् देशे वर्तते, सः प्रत्यक्षेण देवदत्तं गृह्णाति, तस्य तु अनुमितिः भवितुमर्हति। यस्तु क्वचित् गृहे अवस्थितः तदनन्तरं गृहमपि अतीत्य तृतीयगृहे देवदत्तं केनचित् प्रमाणेन अवगतवान्। कस्मिंश्चित् गृहे उपविष्टः, पार्श्वगृहे अन्यः वर्तते, तदनन्तरगृहे देवदत्तः वर्तते। केचन तृतीयगृहे चतुर्थगृहे वर्तमानान् जनान् सम्यक् जानन्ति, तत्र न गच्छन्ति, तेषां विषये सम्यक् अवगच्छन्ति, सम्यक् अवगत्य स्थापयन्ति। सः किं करोति, कुत्र गच्छति, कुतः आयातः, कुत्र गच्छति इत्यादि जानन्ति किल। केनचित् प्रमाणान्तरेण अवगतवान्, तृतीयगृहे देवदत्तः अस्ति इति अवगतवान्, केनचित् प्रमाणेन अवगतवान्। सः तद्गृहातिरिक्ते मध्यगृहे देशान्तरेषु च सर्वेषु अभावं देवदत्तस्य केन लिङ्गेन प्रतीयात्। मध्यमगृहे देवदत्तस्य अभावः वर्तते, देशान्तरेषु देवदत्तस्य अभावः वर्तते। इदं सर्वमपि सः कथं प्रतीयात्, सः कथं जानीयात्? अनुमानेन ज्ञातुं न शक्नोति इति। तत्र अनुमानं न प्रवर्तते, अर्थापत्तिरेव प्रवर्तते इति वदति। सः त्यजति वा अथ इति प्रश्नं करोति। क्वचित् देवदत्तं पश्यन् तद्देश व्यतिरिक्ते च प्रत्यासन्ने देशे तदभावम् अवगच्छन् अन्येषापि सर्वदेशानां प्रत्यासन्नदेशवत् तद्देश व्यतिरिक्तत्वात् तच्छून्यता अनुमिमीते इति। तत्र अयमाशयः। कश्चन देवदत्तं प्रथमगृहे पश्यति, तद्देश व्यतिरिक्ते प्रत्यासन्ने देशे द्वितीयगृहे देवदत्तः नास्ति इति अवगतवान्। प्रत्यासन्न देशवत् अन्ये सर्वेपि देशाः देवदत्तशून्याः इति अनुमिनोति। कुतः? सम्प्रतिपन्न देशव्यतिरिक्तत्वात्। कस्मिंश्चित् देशे देवदत्तो दृष्टः, तद्व्यतिरिक्त प्रत्यासन्ने देशे देवदत्ताभावो ज्ञातः। अनुमानं कथं भवति? देशान्तरं देवदत्त अयुक्तं, देशान्तरं देवदत्तशून्यं, देशान्तरं देवदत्तशून्यं। प्रथमदेशव्यतिरिक्तत्वात् देवदत्त अधिष्ठित समीपदेशव्यतिरिक्तत्वात् प्रत्यासन्नदेशवत् इति अनुमानं भवति। भवता अनुमानमेव न भवति इत्युक्तं किल, अनुमानं भवति। इदानीं पश्यतु, किं मया उक्तं? देशान्तरं देवदत्तशून्यं। श्रीरङ्गे प्रकृतम् अनुसरामः, श्रीरङ्गम् आगच्छामः, श्रीरङ्गं देवदत्तवत्तया अस्माभिः गृहीतं। देशान्तरं श्रीरङ्गव्यतिरिक्तं स्थलं देवदत्तशून्यं। एतद्देशव्यतिरिक्तत्वात् प्रत्यासन्न उत्तमर्कोविल्वत् अथवा श्रीरामस्य तिरुवानकावलवत् भवतु इति अनुमानं भवितुमर्हति किल इति। तत्रापि विरुद्धा व्यभिचारित्वं तद्वदेव हि गम्यते। समीपदेशभिन्नत्वात् चैत्राधिष्ठितदेशवत् इति वार्तिके एव दूषणमुक्तं, तस्माद् अर्थापत्तिरेव इयं। तत्र प्रश्नः कः कृतः? तत्र अर्थापत्तिः नास्ति, अनुमानमेव इति उक्तमस्ति। तत्र विरुद्धा व्यभिचारित्वं दूषणमुक्तं। तत्र वार्तिकारेण इदम् उक्तमस्ति, विरुद्धा व्यभिचारित्वम् इति किञ्चित्। मया भवतां सविधे पूर्वम् उक्तं वा न स्मर्यते। तत्र
वार्तिके न्याय वार्तिके प्रायः उपनवति हेत्वाभासः उक्तः। वाचस्पतिमिश्रैः एक शतम् 80-100 हेत्वाभासाः तदुपरि कृताः सन्ति। इदानीन्तनाः नवीनः सर्वमपि त्यक्त्वा पञ्चहेत्वाभासान् वदन्ति। तत्रापि कतिचन हेत्वाभासान् एव स्वीकृत्य विचारयन्ति। कतिचन हेत्वाभासान् वक्तव्यं चेत् हेत्वाभास सामान्यलक्षणम् आश्रित्य प्रायः 80-अधिककरोडपत्राणि सन्ति। 80-अधिककरोडपत्राणि सन्ति। सत्प्रतिपक्षमाश्रित्य प्रायः 50 करोडपत्राणि सन्ति। अत्र एव मुग्धाः एते। विरुद्धाव्यभिचारित्वं तद्वदेव हि गम्यते, तद्वदेव हि गम्यते। भवता तद्वदेव हि गम्यते इत्यस्य विवरणं भवति। चैत्रयुक्तमेव गम्यते, देवदत्तयुक्तमेव गम्यते। समीपदेशभिन्नत्वात् चैत्राधिष्ठितदेशवत्। देवदत्तस्थाने चैत्रं स्थापयामः। यतः वार्तिकारेण चैत्रः इत्येव किल उक्तमस्ति, तत्र भवति तद् देशान्तरं चैत्रयुक्तं। भवता किम् उक्तं? देशान्तरं चैत्रशून्यम् इति अनुमानं भवता उक्तं। वार्तिकारेण उच्यते देशान्तरं चैत्रयुक्तं। चैत्र अधिष्ठित समीपदेश व्यतिरिक्तत्वात्, चैत्र अधिष्ठित समीपदेश व्यतिरिक्तत्वात् तदधिष्ठित देशवत् इति। तत्र प्रश्नः देवदत्त संयुक्त देश व्यतिरिक्तत्वात् हेतोः देशान्तरं देवदत्त शून्यम् इत्युक्तं। देवदत्ते एव आगच्छामः। देशान्तरं देवदत्त शून्यं देवदत्त अधिष्ठित देश व्यतिरिक्तत्वात् इति अनुमानं भवता उक्तम्। अत्र दोषः कः इति चेत् देशान्तराणि देवदत्त संयुक्तानि वा न वा इति संशयः वर्तते। अयम् आशयः देशान्तराणि देवदत्त शून्यानि इति वक्तव्यम्। प्रश्नः कः? देशान्तराणि देवदत्त शून्यानि इति भवता अनुमातुं न शक्यते। हेतुः कः? देवदत्त संयुक्त देश व्यतिरिक्तत्वादिति। देवदत्त संयुक्त देशः अयं देशः, तद् व्यतिरिक्त देशः देशान्तरं। तत्र देवदत्तः अस्ति वा न वा इति भवता कथं ज्ञातं? यदि अस्ति इति मन्यतां, तत्र देवदत्त संयुक्त देश व्यतिरिक्तत्वं न भविष्यति। यदि नास्ति इति मन्यतां, तदानीं देवदत्त संयुक्त देश व्यतिरिक्तत्वं संभवति। तर्हि हेतुरेव देशान्तरेषु संदिग्धः भवति चेत् विरुद्धाव्यभिचारित्वम् इति उच्यते। अत्र दोषः विरुद्धाव्यभिचारित्वम् इति। अत्र तद्वदेव हि गम्यते इत्युक्तं किल। इदं पश्यतु, तद्वदेव हि गम्यते इत्यत्र एवं प्रयोगः उक्तः। देशान्तरं देवदत्तयुक्तं देवदत्ताधिष्ठित समीपदेश व्यतिरिक्तत्वात् तदधिष्ठित देशवत् इति। तत्र प्रश्नः देवदत्ताधिष्ठित समीपदेशः कश्चन, देवदत्ताधिष्ठित समीपदेश व्यतिरिक्तत्वात् देवदत्ताधिष्ठितः कश्चन देशः, तत्समीपदेशः पार्श्वगृहं, तद्व्यतिरिक्तत्वं कुत्र अस्ति? देवदत्तदेशे वर्तते। तत्र यथा अस्ति तथा देशान्तरेपि वर्तते। देवदत्ताधिष्ठित समीपदेशः पार्श्वगृहं, तत्र देवदत्तः नास्ति। तद्व्यतिरिक्तत्वं यथा देवदत्तगृहे अस्ति तथा देशान्तरेपि अस्ति वा न वा? तर्हि देवदत्तगृहं यथा देवदत्तयुक्तं तथा देशान्तरेपि देवदत्तयुक्तं भवतु इति मया आक्षेपः क्रियते। तदेव उच्यते विरुद्धाव्यभिचारित्वं तद्वदेव हि गम्यते। समीपदेश भिन्नत्वात्, समीपदेशः पार्श्वदेशः, देवदत्त शून्य देशः, तद्भिन्नत्वं देवदत्त देशे यथा भवति तथा देशान्तरेपि भवति इति कृत्वा दूषणं तत्र संभवति। अतः अयं हेतुः अप्रयोजकः इत्युक्तम्।
अनेन हेतुना किमपि साधयितुं न शक्यते इति तत्र एतावदस्तु विरुद्धाव्यभिचारित्वम् इत्यस्ति किल विरुद्धाव्यभिचारित्वं नाम विरुद्धः नाम साध्य विपर्यय साधक हेतुः साध्य विपर्यय साधक हेतुः देशान्तरं देवदत्त शून्यमिति भवता साधयितुं प्रवृत्तं देवदत्तवत्वं साध्य विपर्ययः तत्साधक हेतुः विरुद्धः विरुद्धश्चासौ अव्यभिचारी च विरुद्धा व्यभिचारी अयं हेतु भवता कश्चन हेतुः उच्यते चेत् मया तत्र विरुद्धः कश्चन अव्यभिचारी हेतुः उच्यते अव्यभिचारी हेतुः अयमेव हेतुः देवदत्ताधिष्ठित देश समीप देश व्यतिरिक्तत्वरूप हेतुः अन्यो हेतुः देवदत्ताधिष्ठित देश भिन्न देशत्वं भवता उक्तः हेतुः मया उच्यमानः हेतुः देवदत्ताधिष्ठित देश संयुक्त समीपदेश भिन्नत्वरूप हेतुः अयं हेतुः अव्यभिचारी भवति अयञ्च विरुद्धोऽपि भवति विरुद्धो नाम साध्याभाव साधकः भवति विरुद्धा व्यभिचारी इति उच्यते एवं तत्र एतावदस्तु श्वः वदामि 12 वर्तते।